एवं प्रवर्तितं चक्रम् नानुवर्तयति हयः अघायुरिन्द्रिया रामो मोघं पार्थ स जीवते। एवं प्रवर्तितं चक्रं न अनुवर्तयति इह यः अघायुः इंद्रिय आरामः मोघं पार्थ सह जीवति। एवं प्रवर्तितं चक्रम् नानुवर्तयति हयः अघायुरिन्द्रिया रामो मोघं पार्थ स जीवति। एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रिया रामो मोघं पार्थ स जीवति। एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रिया रामो मोघं पार्थ स जीवति। एवं प्रवर्तितं चक्रं